त्रयोविंशः सर्गः। इत्युक्त्वा मैथिलीं राजा रावणशत्रुरावणः सन्दिश्य च ततः सर्वा राक्षसीर्निजगामः निष्क्रान्ते राक्षसेन्द्रे तु पुनरन्तःपुरं गते राक्षस्यो भीमरूपास्ताः सीतां समभिदुद्रुवुः ततः सीतामुपागम्य राक्षस्य क्रोधमूर्छिताः परं परोषया वाचा वैदेहीमिदमब्रुवन् पौलस्त्यस्य वरिष्ठस्य रावणस्य महात्मनः दशग्रीवस्य भार्या त्वं सीतेन बहुमन्यसे ततस्त्वेकजटा नाम राक्षसी वाक्यमब्रवीत् आमन्त्र्य क्रोधतां राक्षी सीतां करतलोदरीम् प्रजापतीनां षण्णां तु चतुर्थोऽयं प्रजापतिः मानसो ब्रह्मणः पुत्रः पुलस्त्य इति विश्रुतः पुलस्त्यस्य तु तेजस्वी महर्षिर्मानसः सुतः नाम्ना स विश्रवा नाम प्रजापतिः समप्रभः तस्य पुत्रो विशालाक्षी रावणशत्रुरावणः तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि मयोक्तं चारु सर्वाङ्गे वाक्यं किं नानुमन्यसे ततो हरे जटा नाम राक्षसी वाक्यमब्रवीत् विवृत्य नयने कोपान्मार्जारसदृशिक्षणा येन देवास्त्रयस्त्रिंशदेवराजश्च निर्जितः तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि वीर्योऽसि तस्य शूरस्य सङ्ग्रामेष्वणि वर्तिनः बलिनो वीर्ययुक्तस्य भार्या त्वं किं न लिप्ससि प्रियां बहुमतां भार्यां त्यक्त्वा राजा महाबलः सर्वासां च महाभागां त्वामुपैष्यति रावणः संवृद्धं स्त्रीसहस्रेण नानारत्नोपशोभितम् अन्तःपुरं तदुत्सृज्य त्वामुपैष्यति रावणः अन्या तु विकटा नाम राक्षसी वाक्यमब्रवीत् असकृद्भीमवीर्येण नागागन्धर्वदानवाः निर्जिता समरे येन सते पार्श्वमुपागतः तस्य सर्वसमृद्धस्य रावणस्य महात्मनः किमर्थं राक्षसेन्द्रस्य भार्या त्वं निच्छसेधमे ततस्तां दुर्मुखी नाम राक्षसी वाक्यमब्रवीत् यस्य सूर्यो न तपति भीतोदयस्य स मारुतः न वापि स्मायतामापाङ्गे किं त्वं तस्य न तिष्ठसे पुष्पवृष्टिं च तरवो मुमुचुर्यस्य वैभयात् शैलाशुश्रुवपानीयं जलदाशश्च यदि ते शैलाशुश्रुवपानीयं जलदाश्च यदिच्छति तस्य नैरृतराजस्य
राजराजस्य भामिनी किं त्वं न कुरुषे बुद्धिं भार्यास्थे रावणस्य हि साधुते तत्त्वतो देवी कथितं साधु भामिनी गृहाण सुस्मिते वाक्यम् अन्यथा न भविष्यसि। इत्यर्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुंदरकांडे त्रयोविंशः सर्गः।